क्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ इन्द्र ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ इन्द्र ॐ इन्द्र इन्द्र ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ इन्द्र इन्द्र ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा ॐ इन्द्र त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। ॐ त्रतारमिन्द्रं अवितारमिन्द्रं हवे हवे सुरमिन्द्रं यामि शक्रं पुरोहितमिन्द्रं स्वस्ति न भगवाधातमिन्द्रः स्वाहा इदमिन्द्राय। त्रतारमिन्द्रं ॐ इन्द्र दैवी विशो मरुत्व वर्तमान भवेन्द्र चन्द्रं देवी विशो मरुत्वान् वर्तमान भवान् एवमेव जजमान देवी विश्वविश्वमानुष्ठान वर्तमान भूयासु स्वाहा इदमिन्द्राण्यै। ॐ इन्द्र दैवी विशो मरुत्व वर्तमान भवेन्द्र चन्द्रं देवी विशो मरुत्वान् वर्तमान भवान् एवमेव जजमान देवी विश्वविश्वमानुष्ठान वर्तमान भूयासु स्वाहा इदमिन्द्राण्यै। देवीर्विशो मरुतो नु वर्तमानो भवेन्द्र चन्द्रं देवीर्विशो मरुतो नु वर्तमानो भवन् एवमेवं जजमान देवी विश्वविश्वमानुष्ठान वर्तमान भूयासु स्वाहा इदमिन्द्राण्यै। इन्द्र देवी विशो मरुतो नु वर्तमान भवेन्द्र चन्द्रं देवी विशो मरुतो नु वर्तमान भवन् एवमेव जजमान देवी विश्वविश्वमानुष्ठान वर्तमान भूयासु स्वाहा इदमिन्द्राण्यै। ॐ देवी इन्द्र देवी विश्वमरुतो नु वर्तमान भवेन्द्र चन्द्रं देवी विश्वमरुतो नु वर्तमान भवान् एवमेवं।